शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ शंखचक्र गदा पद्मधारिणी कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमामः। ॐ
शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ
शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्। ॐ शङ्खचक्रगदा पद्मधारिणीं कृष्णरूपिणीं स्थितिरूपणं खगङ्गस्थानं वैष्णवीं तं नमाम्यहम्।